सब कुछ दीन्हा आपने, भेंट करूं क्या नाथ। नमस्कार की भेंट लो, जोड़ूं दोनों हाथ। भक्ति भक्त भगवंत हरि, चतुर नाम बपु एक। तिन्हके पद बंदन किए, नाशत विघ्न अनेक। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जय मुदीरयेत, ततो जय मुदीरयेत। बोले वृंदावन विपिन बिहारी लाल की जय। पुनः आप सभी लोगों का काव्यामृतम इस आमुख पटल पर हार्दिक स्वागत एवं अभिनंदन है। मित्रों, पुनः आज हम लोग श्रीमद् भागवत महापुराण प्रथम स्कंध चतुर्दशोध्याय पारायण श्रृंखला में समुपस्थित हैं। इस चतुर्दश अध्याय में अपशकुन दर्शनेन युधिष्ठिरस्य चिंता। महाराज युधिष्ठिर स्वप्न में अपशकुन देखते हैं और अपशकुन के दर्शन से युधिष्ठिर जी को महती चिंता होती है और चिंतातुर परिस्थिति में ही भगवान श्री हरि के धाम से अर्थात द्वारिकापुरी से अर्जुन जी का आगमन होता है। इस प्रसंग का निरूपण इस अध्याय में किया गया है। आइए पारायण प्रारंभ करते हैं। अथ चतुर्दशोऽध्यायः। श्रुत उवाच संप्रस्थिते द्वारकायां जिष्णौ बन्धु दृदृक्षया, ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विशेषितम्। व्यतीताः कतिचिन्मातास्तदा नायात् ततोऽर्जुनः, ददर्श घोररूपाणि निमित्तानि कुरुद्वहः। कालस्य च गतिं रौद्रां विपर्यस्तर्तुधर्मिणः, पापीयसीं नृणां वार्तां, क्रोधलोभां नृतात्मनां। जिह्मप्रायं व्यवहृतं शाठ्यमित्स्रं च सौहृदम्, पितृमातृसुहृदभ्रातृ दंपतीनां च कल्कनम्। निमित्तान्यत्यरिष्टानि काले तनुगते नृणां, लोभाद्य धर्म प्रकृतिं दृष्टो वाचानुजं नृपः। युधिष्ठिर उवाच संप्रेषितो द्वारिकायां जिष्णुर्बन्धु दृदृक्षया, ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम्। गताः सप्ताधुना मासा
भीमसेन तवानुजः नायाति कस्य वा हेतोर्नाहं वेदेदमञ्जसा अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुत्सृशिक्षति यस्मान्नः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः आसन् शपत्नविजयो लोकाश्चायदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् संसतो दूरात् भयं नो बुद्धिमोहनम् ऊर्वक्षिवाहवो मह्यं स्फुरत्यङ्ग पुनः पुनः बेपथुश्चापि हृदये आरादास्यन्ति विप्रियम् शिवैषोद्यन्तमादित्यम् अभिरोत्य नलानना मामङ्गसारमे योऽयम् अभिरेभत्यभिरुभत् सस्ताः कुर्वन्ति मां सभ्यं दक्षिणं पशवो परे बाहांश्च पुरुषव्याघ्र लक्ष्यैरुदतो मम मृत्युदूतः कपोतोऽयम् उलूकः कम्पजन्मनः प्रत्यलूकश्च कुह्वानैरनिन्द्रो शून्यमीक्षतः धूम्रादिशः परिधयः कम्पन्ते भूषहाद्रिभिः निर्घातश्च महांस्तात शाकञ्च स्तनयित्नुभिः वायुर्वाति खरस्पर्शो रजसा विसृजंस्तमः अस्त्रिग्वर्षन्ति जलदा बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि ससङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी नद्यो नदाश्चक्षुभिताः सरांसि च मनांसि च न ज्वलयत्यग्निराज्येन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्त्यवृषभा वृजे दैवितानि रुदन्तीव स्विद्यन्ति ह्युच्चलन्ति च इमे जनपदा ग्रामाः पुरोद्यानाकराश्रमाः भृष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदैः अनन्यपुरुषश्रीभिर्हीना भूर्हत सौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपेध्वजः तं पादयो निपतित मयथा पूर्वमातुरम् अधोवदनमं बिन्दून्
सृजन्तं नयनाब्जयोः विलोक्योद्विग्नहृदयो भिक्षाय मनुजं नृपः प्रक्षति स्म सुहृन्मध्ये संस्मरन् नारदेरितं। युधिष्ठिर उवाच कश्चिदानर्तपुर्यां नः स्वजनाः सुखमाशते मधुभोजदशार्हारः शात्वतान्धकवृष्णयः सूरो मातामहः कश्चित् स्वस्त्यास्ते वाथमारीषः मातुलः सानुजः कच्चित् कुशल्या न कदुन्दुभिः सप्तस्वसारस्तत्पत्न्यो मातुलान्यः सहात्मजाः आशते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयं कच्चिद्राज्याहुको जीवत् त्यसत्पुत्रोऽस्य चानुजः हृदीकः शशुतो क्रूरो जयन्त गदशारणाः आशते कुशलं कश्चित् ध्ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गंभीररयो निरुद्धो वर्धते भगवानुत सुषेणश्चारुदेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचराः सौरेः श्रुतदेवोद्भवादयः सुनन्दनन्द शीर्षण्या ये चान्ये सात्वतर्षभाः अपि स्वस्त्यासते सर्वे रामकृष्णाभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित्पुरेषु धर्मायां सुखमास्ते सुहृद्वृतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधा वाद्योऽनन्तसुखः पुमान् यद्बाहुदण्डगुप्तायां सुपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्वष्टसहस्रयोषितः निर्जित्य संख्ये त्रिदशांस्तथा शिशो हरन्ति वज्रायुधबल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीराह्यकुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिराहृताम्बलात् सभां सुधर्मां सुरसत्तमोचितां कच्चित्तेनामयं तात भृष्टतेजा विभाषि मे अलब्धमानो वज्ञातः किं वा तात चिरोत्सितः कच्चिन्नाभियतो भामैः शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्थिभ्यः आशया यत्प्रतिश्रुतं कच्चित्तं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नात्याक्षीः शरणप्रदः कच्चित्तं नागमो गम्यां वा सत्कृतां स्त्रियं पराजितो वाथ भवान् नोत्तमैर्नाशमैः पथि अपि स्वित्पर्यभुङ्क्तास्त्वं
शम्भोज्जान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान् न यदक्षमम् कच्चित् प्रेष्टतमेनाथ हृदयेनात्मबन्धुना शून्योऽसि रहितो नित्यं मन्यसे तेऽन्यथा नरुक्। श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथम स्कंधे युधिष्ठिर विवर्तो वितर्को नाम चतुर्दशोऽध्यायः। हरि ओम तत्सत्।